ीतं वासो नवकमलिनेत्रं प्रसन्नं नानालङ्कारमुजा मण्डलं रामचन्द्रं विधिज्ञानं चरितं रघुनाथस्य एकैकमक्षरं एक भूषा महापातकनाशनम् ज्ञावानी वल रामं राम राजीव जानकी लक्ष्मणो वेतम जटा मुकुटमंडित सासी तूर धनुर्वाण पाणी नम चरातव जगत्रा तू आविर्भूतम विभु राम रक्षा पटे राजा प्राप्नी सर्व कामदा शिरो मे राघव पा तो बालम पातु दृश्योपातु विश्वामित्रप्रियस्मृति घ्राणं पातु मकत्राता मुखं सौमित्रिवत्सला जिह्वा विद्यानिधि पातु कण्ठं हरत

रामो एताम राम बलो बेताम रक्षा यह सुखी पटे सचिरायु सुखी पुत्री विजयी विजयी भवे पाताल भूतल यो मचारिण छद्मचारिण न दृष्टमी शक्तास्ते रक्षित राम नाम भी रामेति राम भद्रेति रामचंद्रेति वास्मरण नरो नरिपते पापेर मुक्ति मुक्ति च विंदती जगत् चैत्रेक मन्त्रेण राम नामनाभि रक्षितम् यकंठे धारेतस्य करस्ता सर्वसिध्यया

तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ कुण्डरीकृशालाक्षिरकृष्णाजिनाम्रौ नलमूलाशिनो दातौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथसहितो मातरो रामलक्ष्मणौ शरण्यौ सर्वसत्त्वाना श्रेष्ठौ सर्वधनुष्मतां रक्षां गृहन्तारु प्राये तां रघुत्तमौ

वचिखा गच्छन् मनोरथस्माकं राम पातु रामो दाशरथि शिरो लक्ष्मणानुवति काकुस्थपुरुष पुरुष कौसल्ययो रघुतम वेदान्तवेद्योत्तम जानकी इत्येतानि गपे नित्यं मद्भक्तव्यम्

वन्दे लोकाभि रामं रघुकुलतिलकं राघवं रावणारि रामाय राम भद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय आपते श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम कल्पश राम राम श्रीराम राम शरणं भव राम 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 श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वदसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्र स्वामी रामो मत्सता रामचन्द्र सर्वस्व रामचन्द्रो दयालु ैव जाने न जाने दक्षिणे लक्ष्मणो यश्च स्वामी तु जनकात्मजा पुरतो मारुतिर्यस्य त्वं वन्दे रघुनन्दनं लोपाविरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथम्

सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नर्जनं भव बीजानां भर्जनं सुखसम्पदां अर्जनं यमदूतानां रवां रामेति गजनम्

सहस्रनाम तत्तुल्यं रामनामवरामने श्रीरामी रामे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने इति श्रीबुधकौशिक विषये श्रीसीतारामचन्द्रो सम्पूर्णं श्री सीतारामचन्द्रो